Respected teachers, Vaidyas, and dear students, very good morning, Suprabhatam to all of you. Today we are going to start second chapter of Rasratna Samuchya, and I welcome you all in this venture. So let's start. I'll share the screen, and today after Guruji, if Kashyap sir joins, he will recite, and thereafter Dr. Meghna, will you recite today? Okay, Rakshas. And Dr. Praveen will also. So Dr. Praveen will recite, and then will follow Dr. Praveen. Okay. Sakshi, Yes. Guruji, it's me. Hi. Andy? Hello. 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 Just a minute. I'm sharing the screen. गुरुजी अथ द्वितीयोऽध्यायः श्रीगुरुभ्यो नमः हरिः ओम्. एक मिनट I'm opening it. अभ्रवैक्रान्तमाक्षिक Krantamakshiका, Abhravaikrantamakshiका, अभ्युपैक्रान्तमाक्षिक अभ्युपैक्रान्तमाक्षिक I request Kashyap sir also to join, please. विमलाध्रजसस्यकम् Vimala Dvijasakam, बलाद्रिजसस्यकम् चपलो रसकश्चेते चपलो रसकश्चेति चपलो रसकश्चेति Chapalo Rasakascheti, Chapalo Rasakascheti, चपलो ज्ञा रसकश्चेति चपलो रसकश्चेति ज्ञात्वाष्टौ सङ्ग्रहेद्रसान् आत्वाष्टौ सङ्ग्रहेत् रसान् यात्वाष्टौ सङ्ग्रहेत् रसान् Yatvaштौ Sangrahedrasan, Yatvaštौ Sangrahedrasan, ज्ञात्वा अष्टौ सङ्ग्रहेद्रसान् ज्ञात्वा अष्टौ सङ्ग्रहेद्रसान् गौरी तेजः परममृतम् गौरी तेजस परममृतम् एक रह गया देविकाम रजो. गौरी तेजः परममृतम् गुरुजी एक और Gauri यहाँ पर देव्याम रजो भवेद गंधु. देव्या रजो भवे गन्धो रजो भवेन गन्धो देव्या रजो भवेन गन्धो Devya Rajo Bhavet Gandho, Devya Rajo Bhavet Gandho, देव्या रजो भवेत् गन्धो देव्या रजो भवेत् गन्धो धातुः शुक्रं तथा भ्रकम् तथा भ्रकम् धातु शुक्रं तथा भ्रकम्
धातुः शुक्रं तथा भ्रकम् धातुः शुक्रं तथा भ्रकम् धातुः शुक्रं तथा भ्रकम् धातुः शुक्रं तथा भ्रकम् गौरी तेजः परममृतम् तेजः परममृतम् गौरी तेजः परममृतम् गौरी तेजः परममृतम् गौरी तेजः परममृतम् गौरी वातपि तेजः परममृतम् गौरी तेजः परममृतम् वातपित्तक्षयगणम् घनम् वातपित्तक्षयघनम् वातपित्तक्षयघ्नम् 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 प्रशमितरुजम् या बोधितरुजम् प्रज्ञाबोधितरुजम् प्रज्ञाबोधि प्रशमितृजम् प्रज्ञाबोधि प्रशमितृजम् प्रज्ञाबोधि प्रशमितृजम् प्रज्ञाबोधि प्रशमितृजम् पश्यमायुष्यमग्रयम् दृश्यम् आयुष्यम् अग्रम् आयुष्यम् ग्रमिक्रयम् वृष्यम् आयुष्यमग्रयम् वृष्यम् आयुष्यम् अग्रयम् वृष्यम् आयुष्यमग्रयम् वृष्यम् आयुष्यमग्रयम् वल्यं स्निग्धं रुचिदमक लं स्निग्धम् रुचिदम् बल्यं स्निग्धम् रुचिदम् बल्यं स्निग्धं रुचिदम् बल्यं स्निग्धं रुचिदम् बल्यं स्निग्धं रुचिदम् बल्यं स्निग्धं रुचिदम् खफं दीपं शीतवीर्य दीपनं शीतवीर्ये कफं दीपनं शीतवीर्ये अकफं दीपनं शीतवीर्यम् अकफं दीपनं शीतवीर्यम् अकफं दीपनं शीतवीर्यम् अकफं दीपनं शीतवीर्यम् ततद्योगैः सकलगदा तत्तुद्योगै सकलगदा तत्तुद्योगै सकलगदः तत्तद्योगैः सकलगदः तत्तद्योगैः सकलगद तत्तद्योगः सकलगदा तत्तद्योगः सकलगदा तद्व्योमसूतेन्द्रबन्धि व्योमस्तूतेन्द्रबन्धी व्योमसूतेन्द्रबन्धी तद्व्योमसूतेन्द्रबन्धी तद्व्योमसूतेन्द्रबन्धी हृद्व्योमसूतेन्द्रबन्धी हृद्व्योमसूतेन्द्रबन्धी राजा हस्तादधस्तदा
राजहस्तात् राजहस्तादधस्तात् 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 समानीतं घनं खनेः मानीतं घनं खने समानीतं घनं खने यत्समानीतं घनं खनेः यत्समानीतं घनं खनेः यत्समानीतं घनं खनेः यत्समानीतं घनं खनेः भवेदक्तुफलदम् भवेत युक्तफलदं भवेत युक्तफलदम् भवेत्तदुक्तफलदम् भवेत्तदुक्तफलदम् भवेतदुक्तफलदं भवेतदुक्तफलदम् निस्सत्त्वं निष्फलं परम् निष्फलं परम् निष्फलं निष्फलं परम् निःसत्त्वं निष्फलं परम् निःसत्त्वं निष्फलं परम् निःसत्त्वं निष्फलं परम् निःसत्त्वं निष्फलं परम् पिनाकं नागमण्डूक पीनाकनागमण्डूक पिनाकनागमण्डूक पिनाकनागमण्डूक पीनाकनागमण्डूक पीनाकनागमण्डूक वज्रमित्यभ्रकं मतम् नित्यं नित्याभरकं मतं वज्र इत्याभ्रकं वज्रम् इत्यभ्रकं मतम् वज्रम् इत्यभ्रकं मतम् वज्रमित्यभ्रकं मतं वज्रमित्यभ्रकं मतम् श्वेतादिवर्णभेदेन आदिवर्णभेदेन श्वेतादिवर्णभेदेन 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 प्रत्येकं तच्चतुर्विधम् एकं तच्चतुर्विधम् प्रत्येकं तच्चतुर्विधम् प्रत्येकं तच्चतुर्विधम् प्रत्येकं तच्चतुर्विधं प्रत्येकं तच्चतुर्विधम् पिनाकं पावको तप्तम् पीनाकं तप्तं पीनाकं पावको तप्तं पिनाकं पावको तप्तम्
पिनाकं पावकोत्तप्तं पिनाकं पावकोत्तप्तं पिनाकं पावकोत्तप्तं विमुञ्चति दलोच्चयम् मुञ्चति दलोच्चयम् मुञ्चति दलोच्चयम् विमुञ्चति दलोच्चयम् विमुञ्चति दलोच्चयम् विमुञ्चति दलोच्चयम् विमुञ्चति दलोच्चयम् तत्सेवितं मलं बुद्धा तत्सेवितं मलं बद्ध्वा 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 मारयत्येव मानवम् मारयत् मानवम् मारयत्येव मानवम् मारयत्येव मानवम् मारयत्येव मानवम् मारयत्येव मानवम् मारयत्येव मानवम् नागाभ्रं नागवत्कुर्या नागाभ्रं नागवत् कुर्या नागवत् कुर्यात् नागाभ्रं नागवत् कुर्यात् नागाभ्रं नागवत् कुर्यात् नागाभ्रं नागवत् कुर्यात् नागाभ्रं नागवत् कुर्यात् दद्धनिं पावकं स्थितं निं पावकस्थितं संस्थितं जग्निं पावक संस्थितं ध्वनिं पावकसंस्थितं ध्वनिं पावकसंस्थितं ध्वनिं पावकसंस्थितं ध्वनिं पावकसंस्थितम् तद्भुक्तं कुरुते कुष्ठं तद्भुक्तं कुरुते तुष्ठं तद्भुक्तं कुरुते तुष्ठं तद्भुक्तं कुरुते कुष्ठं तद्भुक्तं कुरुते कुष्ठं तद्भुक्तं कुरुते कुष्ठं तद्भुक्तं कुरुते कुष्ठम् मण्डलाख्यं न संशयः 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 पुल्त्यो पुल्त्यमण्डूकम् उत्प्लुत्योत्प्लुत्य मण्डूकम् उत्प्लुत्योत्प्लुत्य मण्डूकम् उत्प्लुत्योत्प्लुत्य मण्डूकम् उत्प्लुत्योत्प्लुत्य मण्डूकम् उत्प्लुत्योत्प्लुत्य मण्डूकम् उत्प्लुत्योत्प्लुत्य मण्डूकम् मातं पतति चाभ्रकम्
पतितभ्रकं धमातं पतितभ्रकं ध्मातं पतति च भ्रकम् ध्मातं पतति च भ्रकम् धमातं पतति च भ्रकम् धमातं पतति च भ्रकम् तत्कुर्यादशमरीरोग शरीरोग तत्कुर्यात् शरीरोग तत्कुर्यादश्मरीरोगं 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 तत्कुर्यादश्मरीरोगम् असाध्यं शस्त्रतोऽन्यथा असाध्यं शस्त्रतोऽन्यथा असाध्यं शस्त्रतोऽन्यथा असाध्यं शस्त्रतोऽन्यथा गुरुजी आवाज नहीं आ रही गुरु जी का ऑडियो वज्रा कैन यू हियर मी नाउ जी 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 सर ठीक है वज्राभ्रम वह्नि संतप्तम वज्राभ्रं वह्नि संतप्तं वज्राभ्रं वह्नि संतप्तं वज्राभ्रं वह्नि सन्तप्तं वज्राभ्रं वह्नि सन्तप्तं वज्राभ्रंभनिसन्तप्तं वज्राभ्रंभनिसन्तप्तं निर्मुक्ताशेषवैकृतम आविश निर्मुक्ताशेषवैकृतं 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 निर्मुक्ताशेषुवैकृतं निर्मुक्ताशेषुवैकृतं देहलोहकरं तच्छ देहलोहकरं तच्च देहलोहकरं तच्च देहलोहकरं तच्च देहलोहकरं तच्च सर्वरो देहलोहकरं तच्च देहलोहकरं तच्च सर्वरोगहरं परम सर्वरोगहरं परम् सर्वरोगहरं परं सर्वरोगहरं परं सर्वरोगहरं परं सर्वरोगहरं परम् श्वेतं रक्तं च पीतं च शीतं रक्तं च पीतं च शीतं रक्तं च पीतं च श्वेतं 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 रक्तं च पीतं च कृष्णमेवं चतुर्विधम् कृष्णमेवं चतुर्विधं कृष्णमेवं चतुर्विधम्
कृष्णमेवं चतुर्विधं कृष्णमेवं चतुर्विधम् कृष्णमेवं चतुर्विधं कृष्णमेवं चतुर्विधम् श्वेतं श्वेतक्रियासूक्तं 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 रक्ताभं कर्मणि ताभं रक्तकर्मणि रक्ताभं रक्तकर्मणि रक्ताभं रक्तकर्मणि रक्ताभं रक्तकर्मणि रक्ताभं रक्तकर्मणि रक्ताभं रक्तकर्मणि पीताभमभ्रकं यत्तु ताभम् अभ्रकं यत्तु अभ्रकं यत्तु पीताभम् अभ्रकं यत्तु पीताभम् अभ्रकं यत्तु पीताभमभ्रकं यत्तु पीताभमभ्रकं यत्तु श्रेष्ठं तत्पीतकर्मणि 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 चतुर्विधं वरं व्योम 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 यद्यप्युक्तं रसायने उपयुक्तं रसायने यत् उपयुक्तं रसायने यद्यप्युक्तं रसायने यद्यप्युक्तं रसायने यद्यप्युक्तं रसायने यद्यप्युक्तं रसायने तथापि कृष्णवर्णाभ्रं तथापि कृष्णवर्णाभ्रं तथापि कृष्णवर्णाभ्रं तथापि कृष्णवर्णाभ्रं तथापि कृष्णवर्णाभ्रं तथापि कोटि कृष्णवर्णाभ्रं तथापि कृष्णवर्णाभ्रं कोटिकोटिगुणाधिकं कोटिगुणाधिकं कोटिकोटिगुणाधिकं कोटिकोटिगुणाधिकं कोटिकोटिगुणाधिकम् कोटिकोटिगुणाधिकं कोटिकोटिगुणाधिकम् स्निग्धं प्रथुदलं वर्ण तं पृथुदलं वर्णं पृथुदलं वर्ण स्निग्धं पृथुदलं वर्ण स्निग्धं पृथुदलं वर्ण
स्निग्धं पृथुदलं वर्ण स्निग्धं पृथुदलं वर्ण संयुक्तं भारतोऽधिकम् युक्तं भारतोऽधिकम् संयुक्तं भारतोऽधिकम् संयुक्तं भारतोऽधिकम् संयुक्तं भारतोऽधिकम् संयुक्तं भारतोऽधिकं संयुक्तं भारतोऽधिकम् सुखनिर्मोक्षयपत्रम् निर्मोच्य पत्रम् सुखनिर्मोच्य पत्रम् सुखनिर्मोच्य पत्रं सुखनिर्मोच्य पत्रं सुखनिर्मोच्य पत्रं च सुखनिर्मोच्य पत्रं च तदभ्रंशस्तमीरितम् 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 तद्भ्रंशस्तमीरितं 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 तद्भ्रंशस्तमीरितम् I think we can stop here and we'll continue the rest part tomorrow. Thank you, Guruji. Thank you, Kashyap sir. Thank you, all participants, and thank you for joining us. See you tomorrow morning at the same time. Till then, thank you and keep reading. Thank you. Thank you.